ॐ श्री आदिशङ्कराचार्यविरचितश्रीगुरुपादुकास्तोत्रम् अनन्तसंसारसमुद्रतारानौकायिताभ्यां गुरुभक्तिधाभ्यां वैराग्यसाम्राज्यतापूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनीशाकराभ्यां दौर्भाग्यधा वां बुधमालिकाभ्याम् दूरीकृतानम्रविपत्तितभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नथा ययोः श्रीपतितां समीयुः कदाचिदप्याशु दारिद्रवर्यायः मुकाक्षावाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालिकनीकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां समज्जनाभीष्टततिप्रदाभ्यां नमो नमः नुपाली नृपाली मौलीव्रजरत्नकान्ति सरित्विराजत् रुषकन्यकाभ्याम् नृपत्वताभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारर्का परम्पराभ्यां तापत्रययीन्द्रकग्रेश्वराभ्यां जाड्याब्धिसंशोषणापाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् शमाधिषत्करप्रदवैभाव्याभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधिवान्द्रिस्थिरभक्तिधाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वर्चापराणाम् अखिलेष्टधाभ्यां स्वाहा स्वाहायक्षतुरन्धराभ्याम् स्वान्ताच्छभावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुढाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादाभ्यां गुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिताभ्याम् अनन्तसंसारसमुद्रतरा नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यतापूजनभ्यां नमो नमः श्रीगुरुपादका गुरुपादुकाभ्यां वैराग्यसाम्राज्यपूजनभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् Om um.